शिष्टाचारः न त्याज्यः। चरकाचार्यः आयुर्वेदपितामहत्वेन ख्यातः इति वयं सर्वे जानीमः एव। कदाचित् सः शिष्यैः सह ग्रामप्रदेशे सञ्चरन् आसीत्। औषधीयसस्यानाम् अभिज्ञानं, तेषाम् उपयोगक्रमस्य ज्ञापनं च तस्य उद्देशः आसीत्। एवं सञ्चारावसरे कस्यचित् कृषिक्षेत्रे एकम् अपूर्वं सस्यं तेन दृष्टम्। तत् सूक्ष्मतया दृष्ट्वा चरकाचार्यः अवदत्, एतत्तु अपूर्वं सस्यम्, अस्य औषधीयगुणाः बहवः, बहूनां रोगाणां निवारणे एतत् महोपकारकम् इति। अहो, अस्माकं सौभाग्यम्, इदानीमेव एतस्य पर्णकाण्डमूलादीनि सङ्गृह्णीयाम इति वदन् शिष्यः उत्साहेन सस्यसमीपं प्रस्थातुम् उद्यतः। तावता तं निवार्य चरकाचार्यः अवदत्, अलं तस्य स्पर्शेन क्षेत्रस्वामिनः अनुज्ञां विना सस्यादीनां सङ्ग्रहाय प्रयासः अपराधाय भवेत्। अतः आदौ क्षेत्रस्वामिसमीपगमनं चिन्त्यताम् इति अवदत्। तदा शिष्यः अवदत्, आचार्यवर्य, भवता तु लोकोपकाराय सस्यादिसङ्ग्रहः क्रियते, एतदर्थं कस्यापि अनुज्ञा प्राप्तव्या नास्ति इति राजाज्ञा एव खलु अस्ति। एवं स्थिते एतस्य स्वीकरणाय क्रियमाणं प्रयासं रोद्धुं कः समर्थः इति। चरकाचार्यः शिष्यस्य मुखमेव निर्निमेषं दृष्ट्वा क्षणं विरम्य अवदत्, तादृशी राजाज्ञा अस्ति इति तु सत्यं, किन्तु राजाज्ञा अन्या, शिष्टाचारः अन्यः। अनुज्ञां विना अन्याधीनस्य वस्तुनः स्वीकारः अनुचितः इति तु शिष्टाचारः। राजाज्ञा अस्ति इति हेतोः शिष्टाचारः कथं परित्यज्येत, न त्यक्तव्यः सः इति। शिष्यः स्वस्य व्यवहारस्य अनौचित्यं जानन् शिरः अवनमय्य अतिष्ठत्। क्षणं विरम्य चरकाचार्यः पुनः अवदत्, समाजः अस्मान् अनुकरणार्हान् मन्यते। एतादृशे स्थाने तिष्ठद्भिः तु स्वस्य व्यवहारस्य विषये विशेषजागरूकता वोढव्या। वयमेव शिष्टाचारादीनाम् उपेक्षां यदि कुर्याम तर्हि समाजे नैतिकम् अधःपतनं सम्भवेत्। तत् यथा न भवेत् तथा जागरूकता सर्वदा वोढव्या एव अस्माभिः इति।